Good morning everyone. My name is Kailash. I am studying 5th standard. This Anand Bharati English Medium High School. Today my topic is Bhagavad Gita Slokas. Saptamodhyayah Shri Bhagavanuvacha Maya Saptamana Partha Yogam Yunjan Madasrayah Asamsayam Samagramha Etagnyasnasi Tratsunu ज्ञानं तेहं सविज्ञानम् इदं वक्ष्याम्यशेषतः यज्ञात्वा नेह भूयन्यत् ज्ञातव्यमवशिष्यते मनुष्याणां सहस्रेषु कच्चित् तदति सिद्धयेत् यततामपि सिद्धानां कच्चिन्नां वेति तत्त्वतः भूमिरापोललो वायुः तन्मनो बुद्धिरेव च अहंकार इतीयं मे भिन्ना प्रकृतिरष्टदा अपरेयमितस्मन्यां प्रकृतिं विद्धि मे परां जीवभूता महाबाहो येदं तार्यते जगत् एतद्योनीनि भूतानि सर्वाणि च प्रदारय अहं कृत्स्नस्य जगतः प्रभवप्रलयस्तदा मत्तः परतरं नान्यत् किञ्चिदस्ति धनुञ्जय मयि सर्वमिदं प्रोक्तं सूत्रे मणिगणा इव रसोऽहमस्तु कौन्तेय प्रभास्मि शशिसूर्ययोः प्रणवः सर्ववेदेषु शब्दखे पौरुषं ऋषु पुण्यो गन्धपृथिव्यां च तेजश्चास्मि विभावसौ जीवनं सर्वभूतेषु तपश्चास्मि तपस्विषु बीजं नं सर्वभूतानां विद्धि पार्थ सनातनं बुद्धिमतामस्मि तेजो तेजस्विनामहं बलं बलवतां चाहं कामराजविवर्जितं धर्मो विरुद्धो भूतेषु कामोक्षी बलकक्षमाम्